श्री गुरु चरण कमलेभ्यो नमः। हरि हिरण्यवर्णामहरिणीं सुवर्णरजतस्रजां चन्द्रामिरण्मयीं लक्ष्मीं जातवेदमआव जातवेदलक्ष्मी मनपगामिनीं यस्यामिरण्यं विन्देयं गामस्वं पुरुषाणाम् अश्वपूर्वानतमद्याम् हस्तिनादप्रमोदिनीं श्रियं देवीमुपहोहि श्रीर्मा देवी जुषदां कान्तोऽस्मिदानिरण्यप्राकार माद्रां ज्वलन्तीं द्रौतां तर्पयन्तीं पद्मे स्थिरां पद्मवर्णां तामिह पह्वये श्रियं चन्द्रां प्रवासाय सदा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो धियात वनस्पतिस्तव वृक्षतविल्वः तस्य फलानि तपसानुदन्तु मायान्तरायश्च बाह्य अलक्ष्मी उपेतु मां देवसख कीर्तिश्च मयिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठमल्लक्ष्मीर्नाश्रयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्नुदं मे गृहात् गन्धद्वारान् दुरादर्शान् नित्यपुष्टान् करिष्यीं ईश्वरीं सर्वभूतानां तामिह पह्वये श्रियं मनसः काममाकुतिं वाचः सत्यमधीमहि पशूनां रूपमन्नस्य मैत्रीश्रयतां यतः कर्तमेन प्रजा भूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवत मे गृहे निच देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदमआव आर्द्रां यःकर्णीं यष्टिं सुवर्णामेममालिनीं सूर्यामिरण्मयीं लक्ष्मीं जातवेदमआव तामआव जातवेदलक्ष्मी मनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्योऽस्वान् विन्देयं पुरुषाणां यशुचिप्रतो भूत्वा जुहुयादाज्यमन्वं सूक्तं पञ्चदशर्चञ्च श्रीकामसततं जपेत् पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व पद्मानने पद्मऊरुपद्माक्षि पद्मसम्भवे तन्मे भजति पद्माक्षि येन सौख्यल्लभाम्यहम् अश्वदायि गोदायि धनदायि महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि
पौत्रधनं धान्यम् अस्य स्वतरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यः धनं वसो धनमिन्द्र बृहस्पतिर्वरुण धनमश्विना वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिन मह्यं ददातु सोमिनः नक्रदनचमात्सर्यन् न लोभो न सुवामति भवन्ति कृतपुण्यानां भक्तश्रीषु उक्तजापिनां सरसि जनिलये सरोजहस्ते धवलतरान् सुखगन्धमाल्यशोभे भरवति हरिवल्लभे मनोगे त्रिभुवनभूतिकरि प्रसीदमह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकदमश्रीदश्चिक्लीत इति विश्रुताः ऋषयः श्रियपुत्राश्च श्रीर्देवीर्देवतामतः ऋणरोगादिदारिद्र्यपापक्योदपमृत्यव भयशोकमनस्ताप नश्यन्तु मम सर्वदा श्रीवर्चस्वमायुष्यमारोग्यमाविदा चोपमानं मह्यते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः हरि ओम्।